पञ्चरत्नम् प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरम् पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनम् मन्दस्मितम् मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्ली रक्ताङ्गुलीयलसदङ्गुलि पल्लवाढ्याम् माणिक्य हेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु प्रातन्नमामि ललिताचरणा रविन्दम् भक्तेष्टदाननिरतम् भव सिन्धुपोतम् पद्मासनादिसुरनायक पूजनीयम् पद्माङ्कुशध्वज सुदर्शन लाञ्छनाढ्यम् प्रातस्तुवे परशिवाम् ललिताम् भवानीम् वेद्य विभवाम् करुणा न वद्याम् विश्वस्य सृष्टिविलय स्थितिहेतुभूताम् विद्येश्वरीम् निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगता जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमिदम् ललिताम्बिकायाः सौभाग्यदम् सुललितम् पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियम् विद्यां श्रियम् विमलसौख्यमनन्तकीर्तिम्